శ్రీ గురుభ్యో నమః. సర్వమంగళమాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్ర్యంబకే గౌరి ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ. ಇವತ್ತಿನ ಈ ಸಂಚಿಕೆಯಲ್ಲಿ ನಾವು ಶ್ರೀ ದುರ್ಗಾ ಆಪದುದ್ಧಾರ ಸ್ತೋತ್ರ ಅಥವಾ ದುರ್ಗಾ ಆಪದುದ್ಧಾರಕ ಸ್ತೋತ್ರ ಅಂತ ಹೇಳಲ್ಪಡುವಂತಹ ಆ ಜಗಜ್ಜನನಿ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿಯ ವಿಷಯಕವಾದ ಒಂದು ಸ್ತೋತ್ರವನ್ನು ಕಲಿಯೋಣ. ಸಕಲ ವಿಧವಾದಂತಹ ಆಪತ್ತುಗಳನ್ನು ನೀಗಿಸಿ ಸಕಲ ವಿಧವಾದ ಸಂಪತ್ಪ್ರದವಾದಂತಹ ಫಲಗಳನ್ನು ಕೊಡಲಿ ಅಮ್ಮನವರು ಅನ್ನುವಂತಹ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡೋಣ. ನಮಸ್ತೆ ಶರಣ್ಯೇ ಶಿವೆ ಸಾನುಕಂಪೆ. नमस्ते शरण्ये शिवे सानुकम्पे. ಇನ್ನೊಮ್ಮೆ. नमस्ते शरण्ये शिवे सानुकम्पे. ನಮಸ್ತೆ ಜಗದ್ವ್ಯಾಪಿಕೆ ವಿಶ್ವರೂಪೇ. नमस्ते जगद्व्यापिके विश्वरूपे. नमस्ते जगद्व्यापिके विश्वरूपे. ನಮಸ್ತೆ ಜಗದ್ವಂದ್ಯ ಪಾದಾರವಿಂದೇ. नमस्ते जगद्वन्द्यपादारविन्दे. नमस्ते जगद्वन्द्यपादारविन्दे. ನಮಸ್ತೆ ಜಗತ್ತಾರಿಣಿ ತ್ರಾಹಿ ದುರ್ಗೆ. नमस्ते जगत्तारिणि त्राहि दुर्गे. नमस्ते जगत्तारिणि त्राहि दुर्गे. ನಮಸ್ತೆ ಶರಣ್ಯೇ ಶಿವೆ ಸಾನುಕಂಪೆ. ನಮಸ್ತೆ ಜಗದ್ವ್ಯಾಪಿಕೆ ವಿಶ್ವರೂಪೆ. ನಮಸ್ತೆ ಜಗದ್ವಂದ್ಯ ಪಾದಾರವಿಂದೇ. ನಮಸ್ತೆ ಜಗತ್ತಾರಿಣಿ ತ್ರಾಹಿ ದುರ್ಗೆ. ಎರಡನೇದು, ನಮಸ್ತೆ ಜಗಚ್ಚಿಂತ್ಯಮಾನ ಸ್ವರೂಪೇ. नमस्ते जगच्चिन्त्यमानस्वरूपे. नमस्ते जगच्चिन्त्यमानस्वरूपे. ನಮಸ್ತೆ ಮಹಾಯೋಗಿ ವಿಜ್ಞಾನ ರೂಪೇ. नमस्ते महायोगि विज्ञानरूपे. नमस्ते महायोगि विज्ञानरूपे. ನಮಸ್ತೆ ನಮಸ್ತೆ ಸದಾನಂದ ರೂಪೇ. नमस्ते नमस्ते सदानन्दरूपे. नमस्ते नमस्ते सदानन्दरूपे. ನಮಸ್ತೆ ಜಗತ್ತಾರಿಣಿ ತ್ರಾಹಿ ದುರ್ಗೆ. ನಮಸ್ತೆ ಜಗಚ್ಚಿಂತ್ಯಮಾನ ಸ್ವರೂಪೇ. ನಮಸ್ತೆ ಮಹಾಯೋಗಿ ವಿಜ್ಞಾನ ರೂಪೇ. ನಮಸ್ತೆ ನಮಸ್ತೆ ಸದಾನಂದ ರೂಪೇ. ನಮಸ್ತೆ ಜಗತ್ತಾರಿಣಿ ತ್ರಾಹಿ ದುರ್ಗೆ. ಅನಾಥಸ್ಯ ದೀನಸ್ಯ ತೃಷ್ಣಾತುರಸ್ಯ. अनाथस्य दीनस्य तृष्णातुरस्य. अनाथस्य दीनस्य तृष्णातुरस्य. भयार्तस्य भीतस्य बद्धस्य जन्तोः. भयार्तस्य भीतस्य बद्धस्य जन्तोः. भयार्तस्य भीतस्य बद्धस्य जन्तोः. त्वमेका गतिर्देवि निस्तारकर्त्री. त्वमेका गतिर्देवि निस्तारकर्त्री. त्वमेका गतिर्देवि निस्तारकर्त्री. नमस्ते जगत्तारिणि त्राहि दुर्गे. अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोस्त्वमेका गतिर्देवि निस्तारकर्त्री कर्त्री नमस्ते जगत्तारिणि त्राहि दुर्गे अरण्ये रणे दारुणे शत्रुमध्ये। अरण्ये रणे दारुणे शत्रुमध्ये। जले सङ्कटे राजगेहे प्रवासे। जले सङ्कटे राजगेहे प्रवासे। अरण्ये रणे दारुणे शत्रुमध्ये। अरण्ये रणे दारुणे शत्रुमध्ये। जले सङ्कटे राजगेहे प्रवासे। जले सङ्कटे राजगेहे प्रवासे। त्वमेका गतिर्देवि निस्तारहेतुः। त्वमेका गतिर्देवि निस्तारहेतुः। त्वमेका गतिर्देवि निस्तारहेतुः। नमस्ते जगत्तारिणि त्राहि दुर्गे अरण्ये रणे दारुणे शत्रुमध्ये। जले सङ्कटे राजगेहे प्रवासे। त्वमेका गतिर्देवि निस्तारहेतुर्नमस्ते जगत्तारिणि त्राहि दुर्गे। अपारे महद्दुस्तरेऽत्यन्तघोरे। अपारे महद्दुस्तरेऽत्यन्तघोरे। विपत्सागरे मज्जतां देहभाजाम्। विपत्सागरे मज्जतां देहभाजाम्। अपारे महादुस्तरेऽत्यन्तघोरे। अपारे महादुस्तरेऽत्यन्तघोरे। विपत्सागरे मज्जतां देहभाजाम्। विपत्सागरे मज्जतां देहभाजाम्। त्वमेका गतिर्देवि निस्तारनौका। त्वमेका गतिर्देवि निस्तारनौका। त्वमेका गतिर्देवि निस्तारनौका। नमस्ते जगत्तारिणि त्राहि दुर्गे अपारे महादुस्तरेऽत्यन्तघोरे। विपत्सागरे मज्जतां देहभाजां। त्वमेका गतिर्देवि निस्तारनौका। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमश्चण्डिके चण्डदोर्दण्डलीला। नमश्चण्डिके चण्डदोर्दण्डलीला। नमश्चण्डिके चण्डदोर्दण्डलीला। समुत्खण्डिता खण्डलाशेषशत्रोः। समखण्डिता खण्डलाशेषशत्रोः। समुत्खण्डिता खण्डलाशेषशत्रोः। त्वमेका गतिर्विघ्नसन्दोहहर्त्री। त्वमेका गतिर्विघ्नसन्दोहहर्त्री। त्वमेका गतिर्विघ्नसन्दोहहर्त्री। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमश्चण्डिके चण्डदोर्दण्डलीला। समुत्खण्डिता खण्डलाशेषशत्रोस्त्वमेका गतिर्विघ्नसन्दोहहर्त्री। नमस्ते जगत्तारिणि त्राहि दुर्गे। त्वमेका समाराधिता। त्वमेका समाराधिता। त्वमेका समाराधिता। ಕೆಲವೊಂದು ಕಡೆ ಸದಾರಾಧಿತ ಅಂತ ಕೂಡ ಇರುತ್ತೆ, ಎರಡೂ ತಪ್ಪಲ್ಲ. ತ್ವಮೇಕಾ ಸದಾರಾಧಿತ ಅಂದ್ರೂ ತಪ್ಪಲ್ಲ, ತ್ವಮೇಕಾ ಸಮಾರಾಧಿತ ಅಂದ್ರೂ ತಪ್ಪಲ್ಲ. ಎಲ್ಲರೂ ಒಂದೇ ಥರ ಹೇಳೋಣ, ಸಮಾರಾಧಿತ ಅಂತ ಹೇಳೋಣ. ತ್ವಮೇಕಾ ಸಮಾರಾಧಿತ ಸತ್ಯವಾದಿನ್ಯನೇಕಾಖಿಲ। त्वमेका समाराधिता सत्यवादिन्यनेकाखिला। त्वमेका सदाराधिता सत्यवादिन्यनेकाखिला। क्रोधना क्रोधनिष्ठा। क्रोधना क्रोधनिष्ठा। क्रोधना क्रोधनिष्ठा। इडा पिङ्गला त्वं सुषुम्ना च नाडी। इडा पिङ्गला त्वं सुषुम्ना च नाडी। इडा पिङ्गला त्वं सुषुम्ना च नाडी। नमस्ते जगत्तारिणि त्राहि दुर्गे। त्वमेका समाराधिता सत्यवादिन्यनेकाखिला क्रोधना क्रोधनिष्ठा इडा पिङ्गला त्वं सुषुम्ना च नाडी। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमो देवि दुर्गे शिवे भीमनादे। नमो देवि दुर्गे शिवे भीमनादे। नमो देवि दुर्गे शिवे भीमनादे। सदा सर्वसिद्धिप्रदातृस्वरूपे। सदा सर्वसिद्धिप्रदातृस्वरूपे। सदा सर्वसिद्धिप्रदातृस्वरूपे। विभूतिः सतां कालरात्रिस्वरूपे। विभूतिः सतां कालरात्रिस्वरूपे। विभूतिः सतां कालरात्रिस्वरूपे। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमो देवि दुर्गे शिवे भीमनादे। सदा सर्वसिद्धिप्रदातृस्वरूपे। विभूतिः सतां कालरात्रिस्वरूपे। नमस्ते जगत्तारिणि त्राहि दुर्गे। ಇಡೀ ಶ್ಲೋಕವನ್ನು ಹೇಳಿ ನೋಡೋಣ, ಶುರು ಮಾಡಿ. नमस्ते शरण्ये शिवे सानुकम्पे। नमस्ते जगद्व्यापिके विश्वरूपे। नमस्ते जगद्वन्द्यपादारविन्दे। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमस्ते जगच्चिन्त्यमानस्वरूपे। नमस्ते महायोगि विज्ञानरूपे। नमस्ते नमस्ते सदानन्दरूपे। नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोस्त्वमेका गतिर्देवि निस्तारकर्त्री। नमस्ते जगत्तारिणि त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये जले सङ्कटे राजगेहे प्रवासे त्वमेका गतिर्देवि निस्तारहेतुर्नमस्ते जगत्तारिणि त्राहि दुर्गे। अपारे महादुस्तरेऽत्यन्तघोरे विपत्सागरे मज्जतां देहभाजा त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणि त्राहि दुर्गे नमश्चण्डिके चण्डदोर्दण्डलीला समुत्खण्डिता खण्डला शेषशत्रोस्त्वमेका गतिर्विघ्नसन्दोहर्त्री नमस्ते जगत्तारिणि त्राहि दुर्गे त्वमेका सदाराधिता सत्यवादिन्यनेकाखिला क्रोधना क्रोधनिष्ठा इडा पिङ्गला त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणि त्राहि दुर्गे नमो देवि दुर्गे शिवे भीमनादे सदा सर्वसिद्धिप्रदातृस्वरूपे विभूतिः सतां कालरात्रिस्वरूपे नमस्ते जगत्तारिणि त्राहि दुर्गे ನಮಸ್ತೆ ಜಗತ್ತಾರಿಣಿ ತ್ರಾಹಿ ದುರ್ಗೆ, ನಮಸ್ತೆ ಜಗತ್ತಾರಿಣಿ ತ್ರಾಹಿ ದುರ್ಗೆ. ಇದಾಗಿತ್ತು ದುರ್ಗಾ ಆಪದುದ್ಧಾರ ಸ್ತೋತ್ರ. ನಾವೆಲ್ಲರೂ ಇದನ್ನು ಚೆನ್ನಾಗಿ ಮತ್ತೆ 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 ಅಭ್ಯಾಸವನ್ನು ಮಾಡಿಕೊಂಡು ಅಮ್ಮನವರ ಅನುಗ್ರಹವನ್ನು ಪಡೆಯೋಣ. ಶ್ರೀ ಜಗದಂಬಾರ್ಪಣಮಸ್ತು.